Namaskaram, this is Gopinath. I am rendering Venkatesa Suprabhatam. Supraja Rama Purva Sandhya Pravartate Uttishta Narasardula Kartavyam Daivamanikam Kausalya Supraja Rama Purva Sandhya Pravartate Uttishta Narasardula Kartavyam Daivamanikam Uttishtottishta Govinda Uttishta Garudadhvaja Uttishta Kamala Kantaya Trailokyam Mangalam Kuru Uttishtottishta Govinda Uttishta Garudadhvaja Uttishta Kamala Kantaya Trailokyam Mangalam Kuru Mata Samasta Jagatam Madhuketa Bhare Vakshobhiharani Manohara Divyamurte Sri Swami Jana Praniyadana Shri Venkatesha Daite Tava Suprabhatam Samasta Jagatam Madhukaita Bhare Vakshobhiharani Manohara Divyamurte Sri Swami Jana Priyadana Shile Sri Venkatesha Daite Tava Suprabhatam Tava Suprabhata Ravindralochane Bhavatu Prasanna Mukhachandra Mandale Vidishankarendra Vanithabhirakshite Vrishasailanath Daite Devanide Atiyadi Saptarishya Akasa Sindhu Kamalani Manoharani Adaya Padayugamachayutam Prapanna Sheshadishekar Vibhu Tava Suprabhatam Janarabdha Mukhavasavadhya Trivikramadishaitam Vipudastu Vanti Bhashad Paditavasara Shuddhimalat Sheshadishekar Vibhu Tava Suprabhatam Isha Prapulla Sarasiruhanadi Kela Bhogadruvadi Sumanohara Padikanam Avati Mandamanalisra Divyagandhai Sheshadishekar Vibhu Tava Suprabhatam Unmilaneta Yugamuttama Pancharasta Patra Vasishta Kadalipana Payasani Mukta Sailila Keli Shukapranni Sheshadishekar Vibhu Tava Suprabhatam Tantri Prakashya Madhuraswaranya Vipanchaya Gayatrancha Charitam Tava Naradopi Bhasha Samagrama Sakruta Rasaranyamayam Sheshadishekar Vibhu Tava Suprabhatam Bhugadvalicha Makaranda Rasanuvidda Jankara Geeta Nirayisha Sevanaya Nirataya Panta Sarasi Kamalodara Virya Sheshadishekar Vibhu Tava Suprabhatam Yoga Ganena Varadan Vimatayamni Goshasanelu Dhrimantana Tirtha Ogaya Loshatakalim Vipadante Kakurvancha Kunjaha Sheshadishekar Vibhu Tava Suprabhatam Padmesha Mitra Sheshaputra Kathalivarga Artum Shriyam Kubulavasya Nijanga Kalya Bhire Ninadima Bhivrati Tivranadam Sheshadishekar Vibhu Tava Suprabhatam Sriman Navishta Varada Kilaloka Bandho Shri Srinivasa Jagadeka Naika Sindho Shri Devatagra Abhjanta Divyamurte Shri Venkatachalapati Tava Suprabhatam Sriman Navishta Varada Kilaloka Bandho Shri Srinivasa Jagadeka Naika Sindho Shri Devatagra Abhjanta Divyamurte Shri Venkatachalapati Tava Suprabhatam Shri Swami Pushkarini Kapalava Nirmalanga Shreyortinohara Viranchi Chandradhya Dware Vasanti Varavetra Hatotamanga Shri Venkatachalapati Tava Suprabhatam Shri Sheshaila Garudacha Katari Narayanadi Vrishabhadi Vrishari Mukhyam Akhyam Tvadiya Vasadera Nisamvadanti. श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवाप्रहृष्टसुरेशकृष्णतवमानधनातिनाथाः बद्धाञ्जलिः प्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। धातीषुदेकविहराज मृगाधिराज नागाधिराज गजराज हयाधिराज स्वस्थविधार मामादिकमन्त्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमभुतकाव्यशौर्यस्वर्भानुकीर्दिव्यशक्तिभक्तपन्दाः त्वद्दासदास शरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। पादापदालिपरितसुपरिहोतमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजन्तरङ्गाः कल्पागमागकलन्याकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वागाप्राग्रशिखराणि निरीक्षमाणाः स्वर्गपवर्गपदवीं परमं स्वयन्तः मात्या मनुष्यभुवने मतिशं जयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिकदयादिगुणामृताब्धे देवादिदेवगदगदैकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिरक्ष्याङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तमवासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणि श्रीवत्सचिह्नशरणागतपारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहरसुन्दरदिव्यमूर्ते कान्ताकुशाम्बुरकुद्विमूलदृष्टे कल्याणनिर्मलगुणाकरदिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमठकोलनृसिंहवन्निन् स्वामिन् परश्रुततपोधनरामचन्द्र शेषानुश्रामयदुगन्धलकल्किरूप श्रीवेङ्कटाचलपते तव सुप्रभातम्। लीलालवङ्गघनसारसुगन्धितीर्थं दिव्यं व्यसक्तिहेमघटेषु पूर्णं त्वत्तादिवैदिकशिखमान्यप्रहस्ताः तीशन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकशानि सरोवराणि सम्पूरयन्ति निलयैः विहङ्गाः श्रीवैष्णवसन्ततमङ्गलास्ते आमाश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवय समाहर्षरस्ते सन्तासनन्दनमुक्तवहस्तयोगिवीर्याः धामान्तिके तव मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुत्तरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्नामचलपरमरेण सुप्रभातं ये मानवा प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये समरतिभ्रां विज्ञां प्रार्थसुलभां परमां प्रसूते। इत्नं वसन्ति चलपमले सुप्रभातं ये मानवा प्रतिदिनं पठितुं प्रवृत्ताः येषां प्रभातसमये स्मृतितरङ्गभाजां प्रज्ञां प्राप्तसुलभां परमां प्रसूते। अम्लाकुचशूषकुङ्कुमतो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। कुचचूचकुङ्कुमतो तरुणानितालनिनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। शतजन्मुखषण्मुखपञ्चमुखप्रमुखाखिलदैवतमौलिमणे शरणागतवत्सलशाननिधे परिपालय मां वृषशैलपते। अतिवेलतया पतन् दुर्विषहीरणवेलकृतैः परदासतरैः परितं त्वरितं वृषशैलपते परया कृपया परिपाह्य रे। अतिवेङ्कटशैलमुदारमते जनताभिमताभिधिखादनतात् परदेवतया गतितान् निगमैः कमलादयितान्न परं कलये। कलवेणुरवावसगोपवधू शतकोटिवृथा समकोटिसमात् प्रतिवल्लभिवाग्यमता सुखदात् वसुदेवसुतान्न परं कलये। अभिरामगुणाकरदाशरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलदे। अवनीतनया कमनीयकरं रजनीशरचारुमुखराम्बुरहं रजनीशरराजतमोमयरं महनीयमहं रघुराममये। सुखमं सुहृदं सुलभं सुगतं स्वनिजं च सुखाय ममोघशरम् अपहाय रघुवन्तमन्यमहं न कञ्चन कञ्चन चातु भजे। विना वेङ्कटेशं ननाथो ननाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। वेङ्कटेशं ननाथो ननाथ सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरतस्ते पदाम्बोजयुग्मा प्रणामेच्छया सेवां करोमि। प्रकृतेव साहित्य नित्या सेवाफलत्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् शेषान्वितान् हरे क्षमस्सत्त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषान् शेषान्वितान् हरे क्षमस्सत्त्वं शेषशैलशिखामणे। ईशानां जगदोऽस्य वेङ्कटपते विष्णो परां प्रेयसी तद्वक्षस्त्रनित्यवासरधिकान् तक्षान्ति संवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मां सनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। जगोऽस्य वेङ्कटपते विष्णो परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्शान्तिसंवर्धिनी पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्तां श्रियं वात्सल्यादिगुणोज्ज्वलां भगवतीं वन्दे जगन्मातरम्। श्रीमन्कृपाजलनिधे कृतसर्वलोकसर्वज्ञशक्तवत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। कृपाजलनिधे कृतसर्वलोकसर्वज्ञशक्तनववत्सल सर्वशेषिन् स्वामिन् सुशीलसुलभाश्रितपारिजात श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। आनानुरारितसुजातसुगन्धपुष्पसौरभ्यसौरभकरौ समस्तिवेणौ सौम्यौ सदानुभवनेऽपि नवानुभाव्यौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। वेङ्कटेशचरणौ शरणं प्रपद्ये। लेखामयाद्वशसुधाकलसातपुत्रवज्रांशाम्बुरकल्पकशङ्खचक्रैः भव्यैरलङ्कृतरौ प्रार्थनशिनैः श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सद्यो विकासमुदित्वरसादरङ्गसौरभ्यनिर्भरसरौरसौम्यवार्तां सम्यक् विलेखयन्त्रौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सुप्रेमभीतिकमलाकरपल्लवाभ्यां संज्ञाभवनेऽपि सपादिकलामधानौ कान्ताववामनासगोचरसंयोजन्तौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। लक्ष्मीमहीतनुरूपनिजानुभावनीलादिदिव्यमहतीकरपल्लवानाम् आरुण्यशङ्करमनन्तकिलचन्द्रसागौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। नित्यानवद्वेदि शिवादिकिरीटकोटिप्रदीप्तदीप्तनवरत्नमहापरोहै नीराजनाविधि मुदारमुपाददानौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। विष्णोपदे परमविष्टितपरस्मौ यौ मौद्वयुत्स इति भोग्यवतजातौ भूयो दधेति तव प्राणिततपाणिजाौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। शरणं प्रपद्ये। मन्मथनीतिकल्याणविकटाटवीषु श्रीवेङ्कटारिशिखरे शिरसि सिन्दनं चित्ते प्रणयामनसां समामयन्ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। अवैनहर्षद्यानशीलकमीरपुष्पौ श्रीवेङ्कटेशशिखराभरणायमानौ आनन्दिताखिलमनोयनभूतावेतौ श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। प्राया प्रसन्नजनता प्रथमाय गायौ मधुस्थानशिशिरमौ प्राप्तौ परस्परप्रधानौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्त्वोऽसुररिष्टसुरदेव पद्मानुभुजेन सहस्रदान दयादुदगञ्चलेन सौम्योपयन्तु मुनीनामदक्षितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। सत्योऽसुरीतसव्यपद्मभुजेन समस्तरानदय्याददानचलेन सौम्योपयन्तु मुनीनामदक्षितौ ते श्रीवेङ्कटेशचरणौ शरणं प्रपद्ये। श्रीशैलगडिकाय त्वादिभावे प्राप्ये तवावि स्वयं प्रीत्या नित्यासिताय निर्वद्यगुणाय तुभ्यं स्वामिं करो विषयीरसञ्जुमाह्यम्। ये प्रदान्त्या नित्याचिताय निरवद्यगुणाय तुभ्यं स्वामिं किङ्करू विषगीर्षसन्ततयायमाह्यम्। श्रीयाकान्ताय कल्याणनिधिये निधिये श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीकान्ताय कल्याणनिधिये निधियेऽर्थिना श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। लक्ष्मी स्वाभिमलोकसुभुरु विक्रमचक्रुसे चक्रुसे सर्वलोकानां वेङ्कटेशाय मङ्गलम्। श्रीवेङ्कटारिशृङ्गारमङ्गलाभरणाग्रये मङ्गलं निवासाय वेङ्कटेशाय मङ्गलम्। सर्वाय सौन्दर्यसम्पदा सर्वचेतसां सदा सन्मोहनायास्तु वेङ्कटेशाय मङ्गलम्। नित्याय निरवद्या सत्यानन्दचिदाम्बने सर्वान्तरात्मने श्रीमद्वेङ्कटेशाय मङ्गलम्। सर्वविधि सर्वशक्तिये सर्वशेषिणे सुलभाय सुशीलाय वेङ्कटेशाय मङ्गलम्। परस्मै ब्रह्मणे पूर्णकामाय परमात्मने प्रयुञ्जे परत्वाय वेङ्कटेशाय मङ्गलम्। अकलाथर्वमनस्मृतमतमनमानुपासिताम् ऐत्यमृत्यरूपाय वेङ्कटेशाय मङ्गलम्। वेङ्कटेशाय मङ्गलम्। दयामृततयाङ्गिन्यतारण्यसीतालयी अपगशैचिचलै विश्वं वेङ्कटेशाय मङ्गलम्। शुभाङ्गसंहतीनां सुष्माहतमाये सर्वर्तिसमर्थातु वेङ्कटेशाय मङ्गलम्। श्रीवैकुण्ठविरक्ता स्वामी पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। पुष्करिणी तटे रमया रममाणाय वेङ्कटेशाय मङ्गलम्। श्रीमत्सुन्दररानाथमणिमासनवासिनी सर्वलोकनिवासाय श्रीनिवासाय मङ्गलम्। मङ्गलाशासनपरै मदाचार्य पुरोगमै श्रीवरच्च पूर्वैराचार्ये सत्कृतायास्तु मङ्गलम्।